आनन्दलहरी। भवानी स्तोतुं त्वां प्रभवति चतुर्भिर्नवदनैः प्रजानामीशानस्त्रिपुरमथनः पञ्चभिरपि न षड्भिः सेनानिर्दशशतमुखैरप्यहिपतिः तदान्येषां केषां कथय कथमस्मिन्नवसरः घृतक्षीरद्राक्षा मधुमधुरिमा कैरपि पदैः विशिष्यानाख्येयो भवति रसनामात्रविषयः तथा ते सौन्दर्यं परमशिवदृङ्मात्रविषयः कथं कारं ब्रूमः सकलनिगमागोचरपदे मुखे ते ताम्बूलं नयनयुगळे कज्जलकला ललाटे काश्मीरं विलसति गले मौक्तिकलता स्फुरत्काञ्चीशाटी पृथुकटितटे हाटकमयी भजामि त्वां गौरीं नगपतिकिशोरीमविरतं विराजन्मन्दारद्रुमकुसुमहारस्तनतटी नदद्वीणानादश्रवणविलसत्कुण्डलगुणा नताङ्गी मातङ्गी रुचिरगतिभङ्गी भगवती सती शम्भोरम्भोरुह चटुलचक्षुर्विजयते नवीनार्कभ्राजन्मणिकनकभूषा परिकरैः वृताङ्गी सारङ्गी रुचिरनयनाङ्गी कृतशिवा तटित्पीता पीताम्बर ललितमञ्जीरसुभगा ममापर्णा पूर्णा निरवधिसुखैरस्तु सुमुखी हिमाद्रे सम्भूता सुललितकरैः पल्लवयुता सुपुष्पा मुक्ताभिर्भ्रमरकलिता चालकभरैः कृतस्थाणुस्थाना कुचफलनता सूक्तिसरसा रुजां हन्त्री गन्त्री विलसति चिदानन्दलतिका सपर्णामाकीर्णां कतिपयगुणैः सादरमिह श्रयन्त्यन्ये वल्लीं मम तु मतिरेवं विलसति अपर्णैका सेव्या जगति सकलैर्यत्परिवृतः पुराणोऽपि स्थाणुः फलति किल कैवल्यपदवीं विधात्री धर्माणां त्वमसि सकलाम्नाय जननि तमर्दानां मूलं धनधनमनीयाङ्घ्रिकमले त्वमादिः कामानां जननि कृतकन्दर्पविजये सता मुक्तेर्बीजं त्वमसि परमब्रह्ममहिषी प्रभूता भक्तिस्ते यदपि न मया लोलमनसः त्वया तु श्रीमत्या सदयमवलोक्योऽहमधुना पयोदः पानीयं दिशति मधुरं चातकमुखे भृशं शङ्के कैर्वा विधिभिरनुनीता मम मतिः कृपापाङ्गालोकं पितरतरसा साधुचरिते न ते युक्तोपेक्षा मयि शरणदीक्षामुपगते न चेदिष्टं दद्यादनुपदमहो कल्पलतिका विशेषः सामान्यैः कथमितरवल्ली परिकरैः महान्तं विश्वासं तव चरणपङ्केरुहयुगे निधायान्यन्यैवाश्रितमिह मया दैवतमुमे तथापि त्वच्चेतो यदि मयि न जायेत सदयं निरालम्बोलम्बोदरजननि कं यामि शरणम् अयुस्पर्शे लग्नं सपदि लभते हेमपदवीं यथारध्यापाथः शुचि भवति गङ्गौघमिलितं तथा तत्तत्पापैरतिमलिनमन्तर्मम यदि त्वयि प्रेमासक्तं कथमिव न जायेत विमलं त्वदन्यस्मादिच्छा विषयफललाभेन नियमः त्वमज्ञानामिच्छाधिकमपि समर्था वितरणे इति प्राहुः प्राञ्चः कमलभवनाद्यास्त्वयि मनः सदासक्तं नक्तं दिवमुचितमीशानि कुरु तत् स्फुरन्नानारत्नस्फटिकमयभित्ति प्रतिफलत्वदाकारं चञ्चच्छसधर कलासौधशिखरं मुकुन्द ब्रह्मेन्द्र प्रभृतिपरिवारं विजयते तवागारं रम्यं त्रिभुवनमहाराजगृहिणी
निवासः कैलासे विधिशतमखाद्यास्तुतिकराः कुटुम्बं त्रैलोक्यं कृतकरपुटः सिद्धिनिकरः महेशः प्राणेशस्तदवनिधराधीशतनये न ते सौभाग्यस्य क्वचिदपि मनागस्ति तुलना वृषो वृद्धो यानं विषमशनमाशानिवसनं श्मशानं क्रीडा भूर्भुजगनिवहो भूषणविधिः समग्रा सामग्री जगति विदितैव स्मररिपोर्यदेतस्यैश्वर्यं तव जननि सौभाग्यमहिमा अशेषब्रह्माण्डा प्रलयविधिनैसर्गिकमतिः श्मशाने श्वासीनः कृतभसितलेपः पशुपतिः दधौ कण्ठे हालाहलमखिलभूगोलकृपया भवत्याः सङ्गत्याः फलमिति च कल्याणि कलये त्वदीयं सौन्दर्यं निरतिशयमालोक्य परया भियैवासीद् गङ्गा जलमयतनु शैलतनये तदेतस्यास्तस्माद्वचन वदनकमलं वीक्ष्य कृपया प्रतिष्ठामातन्वन् निजशिरसि वासेन गिरिसः विशालश्रीखण्ड द्रवमृगमदाकीर्णघुसृण प्रसूनव्यामिश्रं भगवति तवाभ्यङ्गसलिलं समादाय स्रष्टा चलितपदपांसून्निजकरैः समाधत्ते सृष्टिं विबुधवरपङ्केरुहदृशां वसन्ते सानन्दे कुसुमितलताभिः परिवृते स्फुरन्नानापद्मे सरसि कलहंसालिसुभगे सखीभिः खेलन्तीं मलयपवनान्दोलितजले स्मरेद्यस्त्वां तस्य ज्वरजनितवेडापसरति इति श्रीमदादिशङ्कराचार्यविरचित आनन्दलहरी।